विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्निति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणी। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा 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 हरे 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 राम हरे राम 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 हरे हरे। हरे कृष्णा। हरे कृष्णा माता जी। हरे कृष्ण माता जी। लेखनी अस्ति हस्तः अस्ति ओके। लेखनी हस्ते अस्ति। लेखनी कुत्र अस्ति? लेखनी अत्र अस्ति। लेखनी हस्ते अस्ति। अच्छा, हाँ, हस्ते अस्ति। लेखनी कुत्र अस्ति? लेखनी हस्ते अस्ति। लेखनी हस्ते अस्ति। अस्ति। चमसः अस्ति चषकः अस्ति। चमसः चमसः चषके अस्ति। अस्ति। उत्तमम्। चमसः चषके अस्ति। चमसः कुत्र अस्ति? चमसः चषके चषके अस्ति। चमसः चषके अस्ति। कम चमसः अस्ति कंसः अस्ति। चमसः कंसे अस्ति। कंसे अस्ति। चमसः कुत्र अस्ति? चमसः ये अस्ति। धनस्यूतः अस्ति। धनम् अस्ति। धनं धनस्यूते अस्ति। धनं धनस्यूते अस्ति। पुस्तकमस्ति स्यूतः अस्ति। पुस्तकं स्यूते अस्ति। सम्यक्। पुस्तकमस्ति चित्रम् अस्ति। चित्रं पुस्तके अस्ति। गृहम् अस्ति जननी अस्ति। जननी जननी गृहे अस्ति। कुञ्चिका अस्ति कार्यानम् अस्ति। कुञ्चिका कार्याने अस्ति। बालकः बालके। बालकः बालके। जनकः सहोदरः पुत्रः गायकः आसन्दः विद्यालयः कार्यालयः देवालयः पुस्तकालयः चिकित्सालयः वित्तकोशः वृक्षः स्यूतः धनस्यूतः हस्तः दण्डः चषकः
चषकः चषकः चषके कंसः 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 कंसे चमसः चमसः चमसे उत्तमम् पुस्तकम् पुस्तकं पुस्तके पुष्पम् पुष्पं पुष्पे फलम् फलं फले वनम् वनं वने गृहम् गृहं गृहे मन्दिरम् मन्दिरं मन्दिरे वनम् वनं वने विमानम् विमानं विमाने कार्यानम् कार्यानं कार्याणि क्रीडाङ्गणम् क्रीडाङ्गणं क्रीडाङ्गणे क्रीडाङ्गणम् क्रीडाङ्गणे उपाहारगृहम् उपाहारगृहे गृहे गृहम् गृहे उपहारगृहे उपाहारगृहे क्रीडाङ्गणम् क्रीडाङ्गणे सम्यक् उत्तमम् ईश्वरी भगिनी बालकः बालके ईश्वरी भगिनी बालकः बालकः बालके विद्यालयः विद्यालयः विद्यालये मन्दिरम् मन्दिरं मन्दिरे कम् अर्थः स्पष्टः किल गौरीशङ्कर महोदय हस्तः हस्तः अन्य हस्तः हस्ते स्यूतः स्यूतः स्यूते गृहं गृहं गृहे सम्यक् स्पष्टमस्ति बालकः बालके विद्यालयः विद्यालये पुस्तकं पुस्तके वाक्यं वदामः जनकः कार्यालयः जनकः कार्यालये अस्ति जनकः विद्यालयः जनकः विद्यालये अस्ति जनकः आपणः जनकः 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 आपणे अस्ति जनकः वित्तकोशः जनकः वित्तकोशे अस्ति जनकः पुस्तकालयः जनकः पुस्तकालये अस्ति जनकः गृहम् जनकः गृहे अस्ति जनकः मन्दिरम् जनकः मन्दिरे अस्ति सिंहः वनम् सिंहः वने अस्ति वानरः वनम् वानरः वने अस्ति वृक्षः वनम् वृक्षः वने अस्ति फलं वृक्षः फलं वृक्षे अस्ति पर्णं वृक्षः पर्णं वृक्षे अस्ति पुष्पं वृक्षः पुष्पं वृक्षे अस्ति वानरः वृक्षः वानरः वृक्षे अस्ति मीनः जलम् मीनः जले अस्ति अस्ति मीनः जले अस्ति जले अस्ति पुस्तकं स्यूतः पुस्तकं स्यूते अस्ति अस्ति पुस्तकं हस्तः पुस्तकं हस्ते हस्ते अस्ति पुस्तकं विद्यालयः पुस्तकं विद्यालये अस्ति सम्यक् उत्तमम्। सम्यक् ईश्वरी भगिनी जनकः विद्यालयः जनकः विद्यालये अस्ति फलं वृक्षः फलं वृक्षे अस्ति जननी मन्दिरम् जननी मन्दिरे अस्ति सम्यक् उत्तमं पूर्णं भगिनि पुत्रः विद्यालयः जी माताजी सुनाई नहीं दिया। पुत्रः विद्यालयः पुत्रः विद्यालये अस्ति जनकः आपणः जनकः आपणे अस्ति जननी गृहम् जननी गृहे अस्ति सम्यक् उत्तमम् ईशा भगिनी पुस्तकं स्यूतः
पुस्तकं स्यूते अस्ति लेखनी हस्तः लेखनी हस्ते अस्ति चित्रं पुस्तकम् चित्रं पुस्तके अस्ति राघवेन्द्र महोदय हस्ते किं किमस्ति वदतु लेखनी हस्ते अस्ति दूरवाणी हस्ते अस्ति पुस्तकं हस्ते अस्ति स्यूतः हस्ते अस्ति हस्ते किं किमस्ति वदतु जनक गृहे अस्ति हम्म, बानर वन बानर वने अस्ति हम्म, पुस्तकं विद्यालये अस्ति उत्तमं सम्यक् अरविन्द महोदय हस्ते किं किमस्ति वदतु लेखनी हस्ते अस्ति चमसः हस्ते अस्ति पुस्तकं हस्ते अस्ति दूरवाणी हस्ते अस्ति उत्तमं सम्यक् जयकुमार महोदय स्यूते किं किमस्ति वदतु लेखनी स्यूते अस्ति धनस्यूते अस्ति पुस्तकं धनम् आम् धनं धनं धनस्यूते अस्ति धनं स्यूते अस्ति पुस्तकं स्यूते अस्ति चषकः दूरवाणी स्यूते अस्ति सम्यक् उत्तमम् अन्य कोऽपि वक्तुमिच्छति वा कृपया अन्म्यूट् करोतु वदतु पुनः भगिनि वदतु करदीप हस्ते अस्ति चषकः हस्ते अस्ति कूपी हस्ते अस्ति उत्तमं सम्यक् स्पष्टं बालकः बालके पुस्तकं पुस्तके जनकः जनके मन्दिरं मन्दिरे स्थालिका अस्ति दीपः अस्ति दीपः स्थालिकायाम् अस्ति दीपः कुत्र अस्ति दीपः स्थालिकायाम् अस्ति दीपः स्थालिकायाम् अस्ति पेटिका अस्ति माला अस्ति माला पेटिकायाम् अस्ति माला कुत्र अस्ति माला पेटिकायाम् अस्ति माला पेटिकायाम् अस्ति दीपः स्थालिकायाम् अस्ति कपाटिका अस्ति वस्त्रम् अस्ति वस्त्रं कपाटिकायाम् अस्ति वस्त्रं कुत्र अस्ति वस्त्रं कपाटिकायाम् अस्ति वस्त्रं कपाटिकायाम् अस्ति उत्पीठिका अस्ति उत्पीठिका अस्ति पुस्तकम् अस्ति पुस्तकम् उत्पीठिकायाम् अस्ति पुस्तकं कुत्र अस्ति पुस्तकम् उत्पीठिकायाम् अस्ति अस्ति सम्यक् पुस्तकम् उत्पीठिकायाम् अस्ति माला पेटिकायाम् अस्ति दीपः स्थालिकायाम् अस्ति स्थालिका स्थालिकायाम् स्थालिका स्थालिकायाम् स्थालिका स्थालिकायां पेटिका पेटिका पेटिकायां पेटिकायां कपाटिका कपाटिका कपाटिकायां कपाटिका कपाटिकायां वाटिका वाटिका वाटिकायां वाटिका वाटिकायां उत्पीठिका उत्पीठिका उत्पीठिकायां बालिका बालिका बालिकायां महिला महिला महिलायां गायिका गायिका गायिकायां अध्यापिका अध्यापिका अध्यापिकायां बालिका बालिकायां अरविन्द महोदय कपाटिका
कपाटिका कपाटिकायाम् उत्पीठिका उत्पीठिका उत्पीठिकायाम् सम्यक् माधुरी भगिनी मापिका मापिका मापिकायां कुञ्चिका कुञ्चिका कुञ्चिकायां जयकुमार महोदय बालिका बालिका बालिकायां गायिका गायिका गायिकायां सम्यक् रञ्जनी भगिनी वाटिका वाटिका वाटिकायां पेटिका पेटिका पेटिकायां दानिका भगिनी छुरिका छुरिका छुरिकायां कुञ्चिका कुञ्चिका कुञ्चिकायां राघवेंद्र महोदय उत्पीठिका उत्पीठिका उत्पीठिकायां स्थालिका स्थालिका स्थालिकायाम् स्थालिका स्थालिकायां सम्यक् मापिका मापिका मापिकायाम् सम्यक् मापिका मापिकायाम् ईशा भगिनी वाटिका वाटिका वाटिकायां बालिका बालिका बालिकायां गायिका गायिका गायिकायां बालिका बालिका बालिकायां पूनम भगिनी कपाटिका कपाटिका कपाटिकायाम् उत्पीठिका उत्पीठिका उत्पीठिकायाम् वैशाली भगिनी मापिका मापिका मापिकायां पांचालिका पांचालिका पांचालिकायां ऋषभानुदास महोदय पेटिका पेटिका पेटिकायां कपाटिका कपाटिका कपाटिकायां वेंकट महोदय उत्पीठिका अस्ति वा अस्तु बालिका बालिकायां मापिका मापिकायां छुरिका छुरिकायां कूपी अस्ति जलम् अस्ति जलं कूप्याम् अस्ति जलं कुत्र अस्ति जलं जलं कूप्याम् अस्ति कूप्याम् अस्ति कूप्याम् अस्ति द्रोणी अस्ति जलम् अस्ति जलं द्रोण्याम् अस्ति जलं कुत्र अस्ति जलं द्रोण्याम् अस्ति द्रोण्याम् अस्ति कूपी कूप्याम् द्रोणी द्रोण्याम् दर्वी अस्ति पायसम् अस्ति पायसं दर्व्याम् अस्ति पायसं कुत्र अस्ति पायसं दर्व्याम् अस्ति लेखनी अस्ति मशी अस्ति मशी लेखन्याम् अस्ति मशी कुत्र अस्ति मशी लेखन्याम् अस्ति मशी लेखन्याम् अस्ति दूरवाणी अस्ति सन्देशः अस्ति सन्देशः दूरवाण्याम् अस्ति सन्देशः कुत्र अस्ति सन्देशः दूरवाण्याम् अस्ति दूरवाण्याम् अस्ति सम्यक् उत्तमम् कूपी कूप्याम् दर्वी दर्व्याम् द्रोणी द्रोणी द्रोण्याम् द्रोण्यां लेखनी लेखनी लेखन्याम् अंकनी अंकनी अंकन्याम् कूपी कूपी कूप्याम् घटी घटी घट्याम् नटी नटी नट्यां नदी नदी नद्याम् नद्याम् नर्तकी नर्तकी नर्तक्यां जननी जननी जनन्याम् पुत्री पुत्री पुत्र्याम् अंकनी अंकन्याम् अंकन्यां काशी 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 काश्यां काश्याम् नदी नदी नद्याम् कूपी कूपी कूप्याम् उत्तमं सम्यक् नदी नद्यां दानिका भगिनी कूपी कूप्यां कूपी कूप्यां रंजनी भगिनी नदी नदी नद्यां
नदी नद्यां। जयकुमार महोदय। पुत्री। पुत्री पुत्र्यां। माधुरी भगिनी। जननी। जननी जन्यां। जनन्यां। जनन्यां। अंकनी। अंकनी अंकन्यां। लेखनी। लेखनी लेखन्यां। उत्तम। अरविंद महोदय। घटी। घटी घट्यां। ईशा भगिनी। कूपी। कूपी कूप्यां। जयकुमार महोदय। लेखनी। लेखनी लेखन्यां। लेखन्यां। गौरीशंकर महोदय। अंकनी। अंकनी अंकन्याम। ईश्वरी भगिनी। घटी। घटी घट्यां। राघवेंद्र महोदय। काशी। काशी काश्यां। मुरारी गोपाल महोदय। नदी। पूनम भगिनी। कूपी। कूपी कूप्यां। वैशाली भगिनी। दर्वी। दर्वी दर्व्यां। महोदय। द्रोणी। द्रोणी द्रोण्यां। सम्यक्। बालकः बालके। पुस्तकं पुस्तके। जननी जनन्यां। बालिका बालिकायां। वाक्यं वदामः। वाटिका। बालिका बालिकायां। वाटिका वाटिकायां। वाटिका वाटिकायां। कपाटिका। कपाटिका कपाटिकायां। पेटिका। पेटिकायां। पेटिकायां। कूपी। कूपी कूपी कूप्यां। लेखनी। लेखनी लेखन्यां। काशी काशी काश्यां। काश्यां। काशी काश्यां। सम्यक्। वाक्यं वदामः। पुष्पं वाटिका अस्ति। पुष्पं पुष्पं वाटिकायाम् वाटिकायाम् अस्ति। अस्ति। आभरणं कपाटिका अस्ति। आभरणं आभरणं कपाटिकायाम् कपाटिकायाम् अस्ति। वस्तु पेटिका अस्ति। वस्तु पेटिकायाम् अस्ति। पेटिकायाम् अस्ति। औषधं कूपी अस्ति। औषधं कूप्याम् अस्ति। मषी लेखनी अस्ति। मषी लेखन्याम् लेखन्याम् अस्ति। अस्ति। विश्वनाथः काशी अस्ति। विश्वनाथः काश्याम् अस्ति। काशी काश्याम् अस्ति। विश्वनाथः काश्याम् अस्ति। सम्यक्। उत्तमम्। बालकः वाटिका। बालकः वाटिकायाम् अस्ति। वाटिकायाम् अस्ति। वाटिके अस्ति। बालिका बालिकायां। वाटिका। पुनः अन्म्यूट् कुर्मः। वाटिका वाटिकायां। बालकः वाटिका। बालकः वाटिकायाम् अस्ति। बालकः वाटिकायाम् अस्ति। शुनकः भौ भौ। शुनकः वाटिका। शुनकः वाटिकायाम् अस्ति। काकः काकः वाटिकायाम् अस्ति। जनकः जनकः वाटिकायाम् अस्ति। वाटिकायाम् अस्ति। वाटिकायाम् अस्ति। वाटिकायाम् वृक्षः वाटिका। वृक्षः वाटिकायाम् अस्ति। पुष्पं वाटिका। पुष्पं वाटिकायाम् अस्ति। भोजनं स्थालिका। भोजनं स्थालिकायाम् अस्ति। पुष्पं स्थालिका। पुष्पं स्थालिकायाम् अस्ति। चमसः स्थालिका। चमसः स्थालिकायाम् अस्ति। चषकः स्थालिका। चषकः स्थालिकायाम् अस्ति। अस्ति। भोजनं पाकशाला। भोजनं पाकशालायाम् अस्ति। जनकः पाकशाला। जनकः पाकशालायाम् अस्ति। जननी पाकशाला। जननी पाकशालायाम् अस्ति।
जलं पाकशाला जलं पाकशालायाम् अस्ति शालायाम् अस्ति पाठशाला बालकः पाठशाला बालकः पाठशालायाम् अस्ति अध्यापकः पाठशाला अध्यापकः पाठशालायाम् अस्ति पुस्तकं पाठशाला पुस्तकं पाठशालायाम् अस्ति सम्यक् वस्त्रं कपाटिका वस्त्रं कपाटिकायाम् अस्ति आभरणं कपाटिका आभरणं कपाटिकायाम् अस्ति धनं कपाटिका धनं कपाटिकायाम् अस्ति उपनेत्रं कपाटिका उपनेत्रं कपाटिकायाम् अस्ति शालायाम् अस्ति लेखनी कपाटिका लेखनी कपाटिकायाम् अस्ति लेखनी पेटिका लेखनी पेटिकायाम् अस्ति धनं पेटिका धनं पेटिकायाम् अस्ति माला पेटिका माला पेटिकायाम् अस्ति भोजनं स्थालिका भोजनं स्थालिकायाम् अस्ति स्थालिका उत्पीठिका पेटिकायाम् अस्ति उत्पीठिकायाम् अस्ति सम्यक् फलम् उत्पीठिका फलं पेटिकायाम् अस्ति उत्पीठिकायाम् अस्ति उपनेत्रम् उत्पीठिका नेत्रम् उत्पीठिकायाम् अस्ति सम्यक् उत्तमम् बालिका बालिकायाम् उत्पीठिका उत्पीठिकायाम् जननी जनन्यां लेखनी लेखन्याम् मशी लेखनी मशी लेखन्याम् अस्ति जलं नदी नद्याम् अस्ति मीनः नदी नद्याम् अस्ति नौका नदी नौका नद्याम् अस्ति नौका नद्याम् अस्ति मीनः नद्याम् अस्ति जलं द्रोणी जलं द्रोण्याम् अस्ति पायसं द्रोणी द्रोण्याम् अस्ति सूपः द्रोणी द्रोण्याम् अस्ति द्रोण्याम् अस्ति सम्यक् सूपः दर्वी अस्ति पायसः दर्वी दर्व्याम् अस्ति जलं कूपी अस्ति औषधं कूपी औषधं कूप्याम् अस्ति क्षीरं कूपी क्षीरं कूप्याम् अस्ति फलरसः कूपी फलरसः कूप्याम् अस्ति सन्देशः दूरवाणी दूरवाण्याम् अस्ति चित्रं दूरवाणी दूरवाण्याम् अस्ति सम्यक् उत्तमं चित्रं दूरवाण्याम् अस्ति सूपः सूपः ओदनम् ओदनम् अन्नम् ओदनम् दधि शाकं शाकं मधुरं रोटिका पर्पटः अवलेहः मदर्स रेसिपी अवलेहः अवलेहः माता जी पूरा नहीं दिख रहा है हाँ अवलेहः शकलादः शकलादः क्वथितं सांबार क्वथितं
क्वथितं पठितं सांबर सांबर पठितं पुनः सूपः सूपः ओदनं नम दधि दधि शाकं मधुरं मधुरं रोटिका अवलेहः पर्पटः दोशा दोशा क्वथितं सांबार क्वथितं क्वथितं उपसेचनम् उपसेचनम् शाल्यपूपः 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 इडली चिन्ता नास्ति इडली शाल्यपूपः शाल्यपूपः सम्यक् उत्तमम् इदानीं स्थालिकायां किं किम् अस्ति वदतु स्थालिकायां स्थालिकायां पर्पटः अस्ति स्थालिकायां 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 शाकमस्ति शालिकायाम् आवलेहमस्ति स्थालिकायां मधुरम् अस्ति स्थालिकायां रोटिका स्थालिकायां पर्पटः उत्तमम् स्थालिकायाम् उत्पीठिकायां कपाटिकायां दानिका भगिनी कपाटिकायां किं किम् अस्ति वदतु कपाटिकायां कपाटिकायां पुस्तकमस्ति वस्त्रमस्ति आभरणमस्ति धनमस्ति लेखनी अङ्कनी दूरवाणी कपाटिका किमस्ति जानाति किल कपाटिका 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 कपाटिकायां किं किम् अस्ति वदतु कपाटिकायां स्यूतः अस्ति कपाटिकायां दानम् अस्ति कपाटिकायां कपाटिकायां स्थालिका अस्ति कपाटिकायां कूपी अस्ति सम्यक् उत्तमम् प्रभुजी उत्पीठिकायां किं किम् अस्ति वदतु उत्पीठिकायां वदति वा महोदय उत्पीठिकायां पुस्तकम् उत्पीठिकायां पुस्तकम् उत्पीठिकायाम् अस्ति कमलः उत्पीठिकायाम् अस्ति कमलम् उत्पीठिकायाम् अस्ति सम्यक् वस्त्रम् उत्पीठिकायाम् अस्ति सम्यक् वाटिकायां किं किम् अस्ति वाटिकायां पुष्पम् अस्ति वाटिकायां फलम् अस्ति वाटिकायां काकः अस्ति वाटिकायां पर्णम् अस्ति वाटिकायां जनकः अस्ति सम्यक् उत्तमं मौलिक पेटिकायां किं किम् अस्ति वदतु पेटिकायाम् औषधम् अस्ति पेटिकायां चषकः अस्ति पेटिकायां कार्यानम् अस्ति एवं वा पेटिकायां कार्यानम् अस्ति वा सम्यक् पेटिकायां पुष्पम् अस्ति किं पेटिका इत्युक्ते किं पेटिका जानाति किल पेटिका पेटिकायां दूरवाणी अस्ति सम्यक् ईश्वरी भगिनी पाकशालायां किं किम् अस्ति वदतु पाकशालायां जनकः अस्ति पाकशालायां भोजनम् अस्ति पाकशालायां
द्रोणी अस्ति पाकशालायां कूपी अस्ति पाकशालायां स्थालिका अस्ति सम्यक् रञ्जनी भगिनी पाठशालायां किं किम् अस्ति पाठशालायां दर्वी अस्ति पाठशाला विद्यालयः पाठशाला पाठशालायाम् अध्यापिका अस्ति पाठशालायां छात्रः अस्ति पाठशालायाम् उत्पीठिका अस्ति पाठशालायां लेखनी अस्ति पाठशालायां पुस्तकम् अस्ति उत्तमम् पूनम भगिनी नद्यां किं किम् अस्ति वदतु इंटरनेट समस्या अस्ति वा पूनम भगिनी वीडियो ऑफ करोति चेत् न सम्यक् न आगच्छति माधुरी भगिनी नद्यां किं किम् अस्ति वदतु पुष्पं नद्याम् अस्ति मीन् नद्याम् अस्ति मीनः सम्यक् मीनः नद्याम् अस्ति जहाज को क्या बोलते नौका नौका नद्याम् अस्ति नद्याम् अस्ति पर्णं नद्याम् अस्ति हाथी गजः नद्याम् अस्ति वा नहीं पश्यतु अत्र महानौका महानौका नद्याम् अस्ति सम्यक् उत्तमम् विद्यालयः विद्यालये बालकः बालके पुस्तकं पुस्तके वनं वने बालिका बालिकायाम् उत्पीठिका उत्पीठिकायां कपाटिका कपाटिकायां नदी नद्यां कूपी कूप्यां सम्यक् वाक्यं वदामः किमपि अरविन्दो धनं कपाटिकायाम् अस्ति वस्त्रं कपाटिकायाम् अस्ति आवरणं कपाटिकायाम् अस्ति जलं नद्याम् अस्ति मीनः नद्याम् अस्ति छात्रः पाठशालायाम् अस्ति छात्रा पाठशालायाम् अस्ति सम्यक् जनकः कुत्र अस्ति जनकः विद्यालये अस्ति जनकः कार्यालये अस्ति जनकः आपणे अस्ति जनकः वित्तकोशे अस्ति जनकः गृहे अस्ति जनकः मन्दिरे अस्ति जनकः वाटिकायाम् अस्ति जनकः देहल्याम् अस्ति जनकः काश्याम् अस्ति जनकः मुम्बै नगरे अस्ति जनकः चेन्नै नगरे अस्ति जनकः देहल्याम् अस्ति जनकः अयोध्यायाम् अस्ति एवम् एकं प्रश्नवाक्यम् अनेकानि उत्तरवाक्यानि वदामः पुस्तकं कुत्र अस्ति पुस्तकं हस्ते अस्ति पुस्तकं स्यूते अस्ति पुस्तकम् आपणे अस्ति पुस्तकम् उत्पीठिकायाम् अस्ति पुस्तकं कपाटिकायाम् अस्ति पुस्तकम् पेटिकायाम् अस्ति पुस्तकं पुस्तकालये अस्ति पुस्तकं विद्यालये अस्ति पुस्तकं गृहे अस्ति एवम् एकं प्रश्नवाक्यम् अनेकानि उत्तरवाक्यानि वदामः वा प्रयत्नं कुर्मः एकं प्रश्नवाक्यं वदामः अनन्तरम् उत्तरवाक्यानि वदामः जयकुमार लेखनी कुत्र अस्ति लेखनी हस्ते अस्ति चषकः हस्ते अस्ति लेखनी कुत्र अस्ति इति एकः प्रश्नः तस्य अनेकानि उत्तरवाक्यानि लेखनी हस्ते अस्ति लेखनी सूते अस्ति लेखनी कपाटिका अस्ति लेखनी उत्पीठिका पूर्णवाक्यं वदामः कपाटिका बालिका बालिकायां कपाटिका कपाटिकायाम् अस्ति लेखनी कपाटिकायाम् अस्ति लेखनी उत्पीठिकायाम् अस्ति लेखनी पेटिकायाम् अस्ति लेखनी अस्ति लेखनी हस्ते अस्ति लेखनी सम्यक् लेखनी आपणे पाठशालायाम् अस्मि सम्यक् उत्तमम् ईश्वरी भगिनी एकं प्रश्नं स्वीकरोतु
पुस्तकं कुत्र अस्ति? पुस्तकं कुत्र अस्ति? पुस्तकम् उत्पीठिकायाम् अस्ति। पुस्तकं पाठशालायाम् अस्ति। पुस्तकं गृहे अस्ति। पुस्तकं कपाटिकायाम् अस्ति। पुस्तकं पाकशालायाम् अस्ति। राघवेन्द्र महोदय, जनकः कुत्र अस्ति? जनकः गृहे अस्ति, जनकः विद्यालये अस्ति, जनकः पाकशालायाम् अस्ति, जनकः विद्यालये अस्ति, जनकः दिल्ली नगरे अस्ति, जनकः विद्यालये अस्ति। सम्यक्, उत्तमं। मौलिका, जननी कुत्र अस्ति? जननी रेल्यानम् अस्ति। रेल्याने रेल्याने अस्ति। जननी घरे अस्ति। गृहं गृहे। जननी गृहे अस्ति। जननी विद्यालये अस्ति। वाटिका जननी। हाँ? जननी वाटिका जननी। मैं समझी। कपाटिका कपाटिकायां। वाटिका जननी विद्यालयाम् अस्ति। बालकः बालके, विद्यालयः विद्यालये। सम्यक्। वाटिका जननी वाटिका जननी वाटिकायाम् अस्ति। सम्यक्, जननी वाटिकायाम् अस्ति। उत्तमम्। गौरीशङ्कर महोदय, धनं कुत्र अस्ति? धनं सारी माता लेटर आई विल टेल। कः वदति धनं कुत्र अस्ति? कृपया हस्तम् उन्नयति। धनं धनस्यूते अस्ति, धनं हस्ते अस्ति, धनं कपाटिकायाम् अस्ति, धनं पेटिकायाम् अस्ति, धनं वित्तकोशे अस्ति। वक्तुं शक्नुमः? वदतु रञ्जनी भगिनी, धनं कुत्र अस्ति? धनं स्यूते अस्ति। धनं धनस्यूते अस्ति। धनं हस्ते अस्ति। धनं कपाटिकायाम् अस्ति। धनम् उत्पीठिकायाम् अस्ति। धनं पाठशालायाम् अस्ति। पेटिकायाम् अस्ति। वित्तकोशः वित्तकोशे अस्ति। सम्यक्, उत्तमम्। कुत्र अस्ति? अन्य कोऽपि वक्तुमिच्छति चेत् कृपया अन्म्यूट् करोतु, वदतु। जनकः कुत्र अस्ति? जननी कुत्र अस्ति? पुत्रः कुत्र अस्ति? धनं कुत्र अस्ति? लेखनी कुत्र अस्ति? वदामः वा? मुरारी गोपालदास वदति। वदति वा? कुत्र अस्ति? धनं कुत्र अस्ति? भोजनं कुत्र अस्ति? फलं कुत्र अस्ति? उत्तरवाक्यमपि वदामः। उत्तरं किमस्ति? भोजनं कुत्र अस्ति? वदतु। भोजनं थालिका अस्ति। बालिका बालिकायां। स्थालिका बालिकायां। स्थालिका। भोजनं स्थालिकायाम् अस्ति। भोजनं थालिकायाम् अस्ति। फलं थालिकायाम् अस्ति। सम्यक्। जलं कूपिकायाम् अस्ति। जननी जनन्यां। कूपी कूप्यां। जलं कूप्याम् अस्ति। दुग्धः कूप्याम् अस्ति। दुग्धं कूप्याम् अस्ति। सम्यक्, उत्तमम्। मम गृहं कुत्र अस्ति? मम गृहं भारतदेशे महाराष्ट्रराज्ये मुम्बई नगरे अस्ति।
मम गृहं गृहं भारतदेशे देशः देशे भारतदेशे महाराष्ट्रराज्ये राज्यं राज्ये महाराष्ट्रराज्ये मुम्बैनगरे मुम्बैनगरं मुम्बैनगरे अस्ति अरविन्द महोदय भवतः गृहं कुत्र अस्ति मम गृहं भारतदेशे महाराष्ट्रराज्ये मुम्बैनगरे अस्ति रञ्जनी भगिनी भवत्याः गृहं कुत्र अस्ति मम गृहं भारतदेशे कर्णाटकराज्ये बेङ्गलूरु अस्ति बेङ्गलूरुनगरे अस्ति बेङ्गलूरुनगरे अस्ति जयकुमार महोदय भवतः गृहं कुत्र अस्ति मम मम गृहं UAE देशे दुबै नगरे अस्ति सम्यक् ईशा भगिनी भवत्याः गृहं कुत्र अस्ति मम गृहं भारतीयदेशे महाराष्ट्रराज्ये मुम्बैनगरे अस्ति जयकुमार महोदय भारते भवतः गृहं कुत्र अस्ति जयकुमार महोदय मम भारते गृहं भारतराज्ये महाराष्ट्रराज्ये मुम्बैनगरे अस्ति मुम्बैनगरे कुत्र अस्ति मुम्बैनगरे उल्लासनगरे अस्ति अरविन्द महोदय भवतः गृहं मुम्बैनगरे कुत्र अस्ति मम गृहं मुम्बैनगरे चेम्बूर् अस्ति चेम्बूर् उपनगरे चेम्बूर् उपनगरे अस्ति सम्यक् उत्तमम् दानिका भगिनी भवत्याः गृहं कुत्र अस्ति मम गृहं भारतदेशे महाराष्ट्रराज्ये डोम्बिवलीनगरे अस्ति उत्तमम् ईश्वरी भगिनी अहं मुम्बैनगरे वसामि भवती कुत्र वसति मम अहं मुम्बैनगरे वसामि भवती कुत्र वसति मम जर्सी सिटी वसामि अहं मुम्बैनगरे वसामि भवती कुत्र वसति मम अहं जर्सी सिटी नगरे वसामि बालकः वसति अहं वसामि भवान् कुत्र वसति भवतः गृहं कुत्र अस्ति भवती कुत्र वसति भवत्याः गृहं कुत्र अस्ति मम गृहं मुम्बैनगरे अस्ति अहं मुम्बैनगरे वसामि मौलिका भवान् कुत्र वसति अहं भारतदेशे महाराष्ट्रराज्यं मुम्बैनगरं नरसपरनगरम् अस्ति नगरे वसामि सम्यक् परस्परं भाषणं कुर्मः अरविन्द महोदय कुत्र अस्ति सम्यक् मम लेखनी कपाटिकायाम् अस्ति भवतः लेखनी कुत्र अस्ति मम लेखनी उत्पीठिकायाम् अस्ति मम गृहं मुम्बैनगरे अस्ति भवतः गृहं कुत्र अस्ति मम गृहं मुम्बैनगरे अस्ति सम्यक् भवतः गृहं कुत्र अस्ति भवान् कुत्र वसति समानमस्ति अरविन्द महोदय जयकुमार महोदय मम गृहे मुम्बैनगरे अस्ति भवतः गृहे कुत्र अस्ति गृहं कुत्र अस्ति मम गृहं मुम्बैनगरे अस्ति मम पुस्तकम् उत्पीठिकायाम् अस्ति भवतः पुस्तकं कुत्र अस्ति मम पुस्तकं हस्ते अस्ति उत्तमं जयकुमार महोदय ईशा भगिनी अस्ति पृच्छतु मम दूरवाणी कपाटिका अस्ति
बालिका भवत् बालिकायां कपाटिका कपाटिकायाम् अस्ति हाँ, कपाटिकायाम् अस्ति भवत्या दूरवाणी कुत्र अस्ति उत्तमम् मम दूरवाणी स्यूते अस्ति। मम मम धनम् उत्पीठिकायाम् अस्ति। भवतः धनं कुत्र अस्ति? मम धनस्यूते अस्ति उत्तमं गृहं मम मम जनकः गृहे अस्ति। भवतः जनकः कुत्र अस्ति? मम जनक कार्यालये अस्ति सम्यक् उत्तमम् ईश्वरी भगिनी मौलिक मम मम पुस्तकम् उत्पीठिकायाम् अस्ति भवतः पुस्तकं कुत्र अस्ति मम पुस्तकं विद्यालयमस्ति विद्यालये मम दूरवाणी पेटिकायामस्ति भवतः दूरवाणी कुत्र अस्ति पश्यतु का अस्ति ईश्वरी भगिनी अस्ति भवत्याः इदानीं तर्जयामि भवत्याः दूरवाणी कुत्र अस्ति मम दूरवाणी कपाटिकायाम् अस्ति गृहं मम गृहं भवतः गृहं कुत्र वसति मम गृहं जर्सी सिटी नगरे अस्ति भवतः गृहं कुत्र अस्ति मम गृहं महाराष्ट्र राज्य मुंबई नगरं नालसोपारा नगरं वसति सम्यक् वदतु अस्ति गृहम् अस्ति अहं वसामि मम गृहं महाराष्ट्रराज्ये किमस्ति भारतदेशे महाराष्ट्रराज्ये मुम्बै नगरे नालासोपारा उपनगरे एवं सम्यक् वदतु उत्तमम् राघवेन्द्र महोदय ऋषभवाणी अस्माकं मम नगरं मम नगरं मुम्बै अस्ति भवान् नगरं कुत्र अस्ति अस्तु एवं पृच्छतु अहं मुम्बै नगरे वसामि भवान् कुत्र वसति एवं पृच्छतु अहं मुम्बै नगरे वसामि भवान् कुत्र वसति भवान् कुत्र वसति अहं पुणे नगरे वसामि भवान् कुत्र वसति सम्यक् अहं मुम्बै नगरे अंधेरी उपनगरे वसामि सम्यक् अग्रे मम पुस्तकं कपाटिकायाम् अस्ति भवतः पुस्तकं कुत्र अस्ति मम पुस्तकं स्यूते अस्ति मम दूरवाणी हस्ते अस्ति भवतः दूरवाणी कुत्र अस्ति मम दूरवाणी गृहे अस्ति कुत्र बालकः बालके हस्तः हस्ते पुस्तकं पुस्तके गृहं गृहे बालिका बालिकायां स्थालिका स्थालिकायां कूपी कूप्यां लेखनी लेखन्याम् अन्य कः वक्तुमिच्छति परस्परं भाषणं कुर्मः माधुरी भगिनी अस्ति वा माधुरी भगिनी दानिका भगिनी अस्ति वा माधुरी भगिनी अस्तु वैशाली भगिनी अस्ति वा वैशाली भगिनी दानिका भगिनी वैशाली अहं तुम्बिवली नगरे वसामि भवती कुत्र वसति
सम्यक्। अहं कनेक्टिकट् नगरी वसामि। पूर्णं वदतु, राज्यं सर्वं हा, वदतु। अहं कनेक्टिकट् राज्ये वसामि। देशस्य नाम किं? पूर्णं वदतु। अहं कनेक्टिकट् नगरी अहम् अमेरिकादेशे वसामि। मम वस्त्रं कपाटिका अस्ति। बालिकायां कपाटिकायाम् अस्ति। भवत्याः वस्त्रं कुत्र अस्ति? मम वस्त्रं कपाटिकायाम् अस्ति। मम दूरवाणी सम्यक्। दूरवाणी हस्ते अस्ति। भवत्याः दूरवाणी कुत्र अस्ति? मम दूरवाणी स्यूते अस्ति। उत्तमं। वैशाली भगिनी, भारते गृहं कुत्र अस्ति? भारते गृहं कुत्र अस्ति? भवत्याः गृहं भारते कुत्र अहं अस्ति? भारते गुजरात राज्ये अहमदाबाद नगरे वसामि। सम्यक्। मम गृहं भारतदेशे अहमदाबाद नगरे अस्ति। उत्तमम्। स्पष्टं वा? कुत्र? बालकः बालके, पुस्तकं पुस्तके, बालिका बालिकायां, जननी जनन्याम्। ये न उक्तवन्तः कृपया एकवारं वाक्यं वदामः, अनन्तरम् अन्य कोऽपि वक्तुमिच्छति वा? कृपया अनम्यूट् कृत्वा वदतु। पुस्तकं कुत्र अस्ति? लेखनी कुत्र अस्ति? जनकः कुत्र अस्ति? धनं कुत्र अस्ति? पुष्पं कुत्र अस्ति? शीघ्रं शीघ्रं वदामः। गृहं कुत्र अस्ति? परस्परं भाषणं कर्तुम् इच्छति चेत् परस्परं भाषणं करोतु। मुरारी गोपाल दास महोदय, गौरीशंकर राव महोदय कर्तुम् इच्छति वा? नास्ति वा? अस्तु, समापयामः तर्हि। शान्तिमन्त्रम् उक्त्वा समापयामः, अनन्तरं भाषणं कुर्मः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। हरे कृष्ण।